तान् पूर्वयान्विदाहुमहे वयं भगं मित्रमदितिं दक्षमश्रिधम् अर्जमनां वरुणं सोममश्विना सरस्वती नः सुभगामयस्करत्। मैं डॉक्टर प्रमाण झा, संस्कृत एम.ए. सहायक प्राध्यापक कितनान कामाख्या संस्कृत महाविद्यालय महरेर मधुबनी। आज दिनांक 28/5/2020 ईस्वी। छात्र एवं छात्राओं, उपशास्त्री द्वितीय वर्ष में वही सामान्य संस्कृत है। संस्कृत निबंध है, उसी पर कुछ गाइडलाइन सिलेबस में 15 नंबर का संस्कृत निबंध दिया गया है। किस तरह से लिखा जाता है, पढ़ा जाता है, उसी पर आज कुछ गाइडलाइन कर रहा हूँ। जैसे जननी जन्मभूमि यस्य स्वर्गादपि गरीयसी अथवा देशभक्ति, किस तरह से निबंध लिखा जाता है। गाइडलाइन है यस्मिन् देशे वयं जन्मधारणं कुर्मः स हि अस्माकं देशः जन्मभूमि वा भवति। जननी इव जन्मभूमि पूज्या आदरणीया च भवति। अस्या जसः सर्वेषां देशवासिनां जसः भवति। अस्या गौरवेन एव देशवासिनां गौरवं भवति। ये जनाः स्वायम्भूतयार्थं देशस्य हितं कुर्वन्ति ते अधमा सन्ति। देशभक्ति सर्वासु भक्तिषु श्रेष्ठा कथ्यते। अनया एव देशस्य स्वतन्त्र रक्षा भवति। अनया एव प्रेरिता बहवो देशभक्ता यथा भगवत सिंह, चंद्रशेखर आजाद प्रभृतयः आत्मोत्सर्गम् अकुर्वन्। झांसीश्वरी लक्ष्मीबाई, राजा प्रताप, मेवाड़ केसरी, शिववीरः च प्रमुखा देशभक्ता अस्माकं देशे जाता। देशभक्ति तरेव व्यक्ति समाज देश कल्याणार्थं परमम् औषधम् अस्ति। मातृभूमि पितृभूमि कर्मभूमि सुजन्मनां भक्तिर्मर्हति देशोऽयं सेव्यः प्राण धारणेरपि। छात्रों एवं छात्राओं, इस तरह से गाइडलाइन निबंध का गाइडलाइन कर रहा हूँ। इस तरह से लिखना पड़ता है। इसी तरह है विद्या सर्वधर्म प्रधानम विद्या ददाति विनयम अथवा विद्या। इस तरह से जो निबंध हो सब विद्या पर इसी तरह से
लिखा जाएगा। विद्याधन धनम सर्वधना प्रधानम कथ्यति सद्या विद्या सदैव वस्तु विवेक भवति। उदाहरणं यथा विद्या ददाति विनयं विनयाति यात् पात्रतां पात्रत्वात् धर्माप्लुत धनात् धर्मं तथा सुखम। जेखाम न विद्या तपोन दानम ज्ञानम न सीनम न गुरो न धर्म ते मर्त्य लोके भूविभार भूता मनुष्य रूपेण मृगाश्चरन्ति। यथा विद्यानाम नरस्वरूपमधिकं प्रच्छन्न गुप्तं धनं विद्या भोगकरी दशः सुकरी विद्या गुरूणां गुरु विद्या बंधुजनो विदेश गमने विद्या परा देवता विद्या राजस्व पूजिता न तो धनम विद्या विहीन पशु। ये तीन प्रकारेण जीवः विद्यया मोक्षं लभते इयं हि विप्रा गौरवं ददाति। विद्या राजसु पूज्यते विद्याधनं दानेन वर्धते। इदं संचयेन क्षयं गच्छति विद्याधनं बन्धुभिः न बट्यते न विभाजति। इदं चोरैः न अपह्रियते। विद्याजनः यह लोके परलोके च सौख्यम् आप्नोति। अस्माभिः विद्या अर्जनीया। यथा विद्या शास्त्रस्य जो विद्ये प्रतिपद्ये आद्या हास्यस्य विद्धति द्वितीया आदर्यते सदा। छात्र एवं छात्राओं विद्या ददाति विनयम विद्याधनम सर्वप्रधानम, इस तरह अगर निबंध आएगा तो सब इसी तरह से निबंध लिखा जाएगा। यह गाइडलाइन मैं कह रहा हूँ। इसी तरह अगर पुस्तकालय पर निबंध रहेगा तो इसका गाइडलाइन इस तरह से है। यत्र विविधानि पुस्तकानि पठनार्थं संगृहीतानि भवन्ति तत् स्थानं पुस्तकालयः उच्यते। तत्र हि त्रिविधः पुस्तकालयः व्यक्तिगतः विद्यालयीयः सार्वजनिकश्च व्यक्तिगतश्च पुस्तकालयः अध्यापकानाम् अन्येषां वृद्धि जीवनां च भवति। विद्यालयस्य अंगं भवति छात्राणाम् अध्यापकानां च ज्ञानवर्धनाय विद्यालयीयः पुस्तकालयः भवति। अत्र शैक्षणिकानि पुस्तकानि संगृहीतानि भवन्ति। निर्धन छात्राणां कृते विद्यालयीयः पुस्तकालयः अत्युपयोगी भवति। सार्वजनिकेषु पुस्तकालयेषु बहुविधानि पुस्तकानि भवन्ति।
पुस्तकालय संपर्कात् शनैः शनैः विद्यारुचि जागृति देशे शिक्षा प्रचारणाय पुस्तकालयानां संख्या वृद्धि कर्तव्या साधुमुच्यते तथा काव्यशास्त्र विनोदेन कालो गच्छति धीमतां व्यसनेन च मूर्खाणां निद्रया कलहेन वा। तो छात्र एवं छात्राओं जो जैसे निबंध दिया गया है 15 नंबर का है, तो विद्या पर कहे हैं, पुस्तकालय पर कहे हैं, देशभक्ति अथवा जननी जन्मभूमि स्वर्गादपि गरीयसी, इस तरह के निबंध लिखना पड़ेगा। एक और राष्ट्रभाषा पर गाइडलाइन कहता हूँ। राष्ट्रस्य जनाः मुख्यतः यां भाषां वदन्ति सा एव राष्ट्रभाषा भवति। हिंदी अस्माकं राष्ट्रभाषा अस्ति। अस्याः भाषायां भारतस्य अधिकाः जनाः वार्तालाप कुर्वन्ति। इयं हि सुबोधा भाषा अस्ति। अल्पेनैव कालेन अस्यां जनाः कुशला भवन्ति। अस्याः साहित्यम् अतिसमृद्धम् अस्ति। इदानीम् अहरह अस्याः विकासः भवति। अस्याम् एव सूर्यकबीर तुलसी प्रसाद प्रमुखा कवयः विराजन्ते। अस्याः उन्नतिः एव राष्ट्रस्य उन्नतिः मूलम्। अतः अस्माभिः सदा अस्याः भाषायाः व्यवहारः कर्तव्यः। भारतवर्ष गाइडलाइन अस्माकं देशः भारतवर्ष अस्ति। अयं हि हिमालयात् रामेश्वरं पर्यन्तं पूरितः द्वारका पर्यन्तं प्रसृतः अस्ति। अत्र गंगा जमुना गोदावरी ब्रह्मपुत्र प्रभृतयः नद्यः अमृतोपमं तोयं वहन्ति। काशी प्रयाग मथुरा प्रवर्त्य तीर्थनागरजः सन्ति। कलकत्ता मुंबई मद्रास कानपुर दुर्गापुर राउरकेला प्रभृतयः उद्योग प्रधानः नागर्यः सन्ति। अत्रैव रामकृष्ण गौतमाः जाताः। गांधी नेहरू पटेल प्रमुखा महापुरुषा अत्रैव उत्पन्नाः। अयं देशः ग्राम प्रधानः कृषि प्रधानश्च कथ्यते। अस्य राष्ट्रभाषा हिंदी अस्ति, या संस्कृत भाषायाः आत्मजा अस्ति। अस्माकं ग्राम गाइडलाइन अस्माकं ग्राम उत्तर प्रदेशस्य बलिया मंडले अस्ति। अयं हि गंगायाः पावने तटे अस्ति। ग्रामं परितः आमवृक्षाः सन्ति। ग्रामं निखका राजपथः अस्ति। ग्रामे ब्राह्मणः क्षत्रिया वैश्या शूद्राश्च निवसन्ति। अत्र शूद्रा निर्धना सन्ति। ते सेवावृत्त्या जीवनयापनं कुर्वन्ति। ग्राम प्रधानः शिक्षितः उदारः च अस्ति। अत्रत्याः
जना कृषि कर्म कुर्वन्ति गोदुग्धं दधि च प्रभृतमात्राया लभते यदा हि क्षेत्राणि अस्य पूर्णानि भवन्ति तदा अस्या शोभा दर्शनीया भवति। वर्षावर्णनम गाइडलाइन वर्षाकाल सुखकर भवति अस्मिन् काले आकाशे मेघा भवन्ति नमः मेघाच्छन्नं भवति ग्रीष्मकालस्य आतपस्य शान्ति भवति सरः जलपूर्णः भवति पन्था कर्दमपूर्णः भवति नवैः हरितैः कृष्णैः पृथिवी आच्छन्ना भवति वृक्षा असनात्वा प्रसन्ना दृश्यन्ते मण्डूका जलाशयेषु गीतं गायन्ति नभसि इन्द्रधनु अतीव रमणीयं दृश्यते नद्यः जलपूर्णा प्रवाहपूर्णाश्च भवति। बसन्तः गाइडलाइन बसन्तः रमणीयः ऋतु अस्ति इदानीं शीतकालस्य भीषणा शीतलता न भवति मन्दं मन्दं वायु चलति विहङ्गा कुञ्जन्ति विविधैः कुसुमैः वृक्षा आच्छादिता भवन्ति कुसुमेषु भ्रमराः गुञ्जन्ति धान्येन धरणी परिपूर्णा भवति कृषकाः प्रसन्ना दृश्यन्ते कोकिलः मधुरं गायति आम्रेषु मञ्जर्गः दृश्यन्ते मञ्जरीभ्यः मधु स्रवति। देशाटनं गाइडलाइन देशेषु अटनं भ्रमणं वा देशाटनं कथ्यते प्राचीनकाले देशाटनं कठिनम् आसीत् तदा पदभ्याम् एव देशाटनं भवति स्म तत्र रमणीयं ज्ञानवर्धकं च आसीत् अधुना देशाटनं विविधैः यानैः क्रियते इदानीं देशाटनं सुखकरम् अस्ति पुरा देशाटनं संकटपूर्णम् आसीत् देशाटनेन ज्ञानं वर्धते देशाटनेन मित्रता वर्धते अनेन देशस्य एकता परिपुष्टा भवति अनेन मनोरञ्जनं भवति अनेन देशभक्ति जागर्ति सत्यम् इदं कथ्यते। देशान्तरेषु बहुविद्या भाषा वेशादि येन ज्ञातं भ्रमता धरणी पृष्ठे तस्य फलं जन्मो नष्टम्। विज्ञानं गाइडलाइन विज्ञानं विशिष्टं ज्ञानं वर्धते अनेनैव अद्य विविधानि चमत्कार पूर्णानि वस्तूनि आविष्कृतानि सन्ति अद्य विज्ञानस्य चमत्कारेण सर्वत्र आश्चर्याणि दृश्यन्ते अपारे हि सागरे लौह तडिः निर्भयं धावति निराधारे व्योमे मानवः आकाशयानेन धावति विद्युत्बलेन शीतकाले उष्णता ग्रीष्मकाले च शैत्यं लभ्यते विशालानि सौधानि विज्ञानबलेन रच्यन्ते रेडियो टेलीविजन टेलीफोन टेलीग्राफादीनि बहूनि वस्तूनि विज्ञानाना
विस्कृतानि सन्ति विज्ञानेन इदानीम् असम्भवानि शोधाध्यानि जातानि मनोरञ्जनस्य बहूनि उपकरणानि च आविष्कृतानि सन्ति विज्ञानं हि अत्रत्य सभ्यतायाः मूलम् अस्ति। प्रिय कवि गाइडलाइन अस्माकं प्रियः कवि तुलसीदासः अस्ति। स हि रामचरितमानसस्य प्रणेता अस्ति। अस्य इदं पुस्तकं भारतस्य भारतीयानां च कण्ठाभरणम् अस्ति। अनेन पुस्तकेन कवि शिरोमणि भारतीय संस्कृते संरक्षणं चकार। अस्मिन् पुस्तके रामायणचरितम् उल्लिखितम् अस्ति। कविना नानापुराण निगम सम्पतं स्वकीयं विचारं च अस्मिन् पुस्तके भाषाबद्धं कृतम्। सरल हिंदी भाषायां लिखितम् इदं पुस्तक अल्पज्ञानं बहु ज्ञातां च कृते अनुशीलनीयम् अस्ति। अत्र रामस्य चरित्रम् अनुकरणीयम् अस्ति। रावणः कुर्वते प्रतीकः अस्ति। रामवर्गीयाः सर्वे जनाः अनुकरणीयाः सन्ति। इदं हि पुस्तकं लोपोपकारणं कलिकल्पमहननं च अस्ति। सदाचार गैरलयं सताम् आचार सदाचार कथ्यते। सज्जना यानि कुर्वाणि कुर्वन्ति तानि एव अस्माभिः कर्तव्यानि। ऋषयश्च वदन्ति यानि अनिन्द्यानि कर्माणि तानि सेवितानि नेतराणि। गुरुजनानां सेवा सरलता सत्य भाषणम् इंद्रिय निग्रहम् अद्रोहः अपैशून्यम् आदि गुणानां गणना सदाचारे भवति। सदाचारवान् जनः दीर्घसूत्री नो भवति। स हि अतीन्द्रितः सदृशः स्वकर्मानुष्ठानं समयेन करोति। सदा मधुरभाषणं करोति। स हि न कस्मैचिदपि दुष्यति। पुरा भारते सर्वे जना सदाचारवन्तः आसन्। इदानीं रामचन्द्रस्य मार्दापुरुषोत्तमस्य जीवनं सदाचारस्य उत्कृष्टम् उदाहरणम् अस्ति। अस्माभिः तस्यैव जीवनम् अनुकरणीयं सत्यमिदमुच्यते। वृत्तं सत्यनेन संरक्षते वृत्तम् इति च याति च अक्षीणो वृत्ततः क्षीणो वृत्तस्तु हतो हतः। गाइडलाइन एका हि सुरभारती कथ्यते। अस्या व्याकरणम् अस्य पाणिनि निर्मितानि सूत्राणि च जगतः सर्वातिशयम् आश्चर्यम्। यस्यां भाषायाम् एव व्यास वाल्मीकि कालिदास भवभूति प्रभृतीनां कविपुर्गवानां वाणी संरक्षिता वर्तते। व्याकरण न्याय वेदान्तादि विषयेषु महती विवेचना अस्याम् एव दृश्यते। अनया भाषाया एव भारतस्य एकता भवितुं शक्नोति। एका एव सर्वासाम् आधुनिकानां भाषाणां जननी अस्ति। अस्या शब्दभण्डार अक्षय अक्षुण्णश्च सदा वर्तते। एका विश्वस्य प्राचीनतमा सुश्रुतमा च भाषा
अस्याम एव चत्वारो वेदा सन्ति अस्या माध्यमेनैव आर्याणाम् अद्यापि सर्वे संस्काराः सम्पन्ना भवन्ति। अतएव वेदम उच्यते संस्कृतं नाम देवी वाग्व्या ख्याता महर्षिभिः। गावो ममाग्रतः सन्तु गावो मे सन्तु पृष्ठतः गावो मे सर्वतः सन्तु गवां मध्ये वसाम्यहम्। गौ अस्माकं माता अस्ति अस्या दुग्धदधि घृतादि पानेन अस्माकं पोषणं भवति। मानवी माता तु कदाचित् एव वर्षाणि पयः पाययति किन्तु एका माता यावत् कण्ठे प्राणाः तिष्ठन्ति तावत् पयः पाययति। अस्या मूत्र पानेनापि आम्यानि नश्यन्ति। अस्या गोमयेन गृहाणि उपलिप्यन्ते। गोमयस्य उपलानि ईन्धनत्वेन प्रयुज्यन्ते। गोमस्य उर्वरकः उत्कृष्टः भवति। अनेन भूमेः उर्वरा शक्तिः रक्ष्यते। गावः वत्सा बलिवर्जा भूत्वा अस्माकं क्षेत्रस्य कर्षणं कुर्वन्ति। कूपेभ्यः जलं कर्षन्ति शतकानि च वहन्ति। गोधन कृषिप्रधानस्य भारतस्य बहुमूल्यं धनम् अस्ति। गवां रक्षणार्थैव ईश्वरोऽपि अत्र गोपालः अभवत्। अस्माकं विद्यालयः गाइडलाइन अयम् अस्माकं विद्यालयः अस्ति। अस्य भवनं भव्यं श्वेतवर्णं च भवति। अस्य प्रधानाध्यापकः बहुज्ञः व्यवहारकुशलः छात्रं प्रियः च अस्ति। अत्र 20 अध्यापकाः सन्ति। एते सर्वे सुयोग्याः सन्ति। अत्र बहवः छात्राः सन्ति। छात्राः अनुशासनप्रियाः सन्ति। विद्यालयस्य क्रीडाप्राङ्गणं सुविस्तृतं हरितदुर्वाच्छन्नं च अस्ति। सायङ्काले तत्र छात्राः क्रीडन्ति। अयं विद्यालयः अस्माकं गौरवस्य पदम् अस्ति। अत्र प्रत्यशब्दं समारोहाः भवन्ति। देशस्य विशिष्टा विद्वांसः नेतारः विविध कलाकुशलाश्च आगच्छन्ति। अत्र छात्राणां शारीरिक मानसिक बौद्धिकाध्यात्मिक योग्यता विकासाय अहर्निशं प्रयत्यते। गंगा गाइडलाइन अस्माकं देशस्य सर्वासु नदीषु गंगा अतिश्रेष्ठा प्रधानम् एव पवित्रा च वर्तते। इयं हिमालयात् निःसृतः बंगसागरे पतति। अस्याः पावने तटे बहुभ्यः विशालाः प्राचीनाः नगराः स्थिताः सन्ति। यथा हरिद्वार प्रयाग वाराणसी पाटलिपुत्रादि। अस्माकं सभ्यता संस्कृति एकु नगरेषु उन्नता जाता। गंगा एव भारतवर्षस्य धार्मिक विचारधारायाः परिचायका अस्ति। गंगाजलम् अतिस्वच्छं कथ्यते। गंगाजलं कदापि अशुद्धं न भवति। अतएव गंगा नदी नित्या पूजनीया वन्दनीया
सेवनीयाश्च भारते जनाः गङ्गायाः जलस्य मात्रं सेवनं न कुर्वन्ति अपि तु देवदत्त पूजयन्ति च। अहमपि गङ्गायाः पावनतटे निवसामि। गङ्गा स्मरण मात्रेण पाप शिरः धुनोति इति कथ्यते। छात्र एवं छात्राओं, आज के उपशास्त्री द्वितीय वर्ष में संस्कृत निबंध 15 नंबर का है। इन सब जो टॉपिक पर कहे हैं इस तरह से निबंध पूछ सकता है, इसी तरह से लिखना होगा, यही गाइडलाइन मैं कहा हूँ।